श्रीगणेशाय नमः। अथ श्री महालक्ष्मी ललिता स्तोत्रम्। चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवदात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मा नन्दिनी हरिसुन्दरी पाशाङ्कुशेक्षुकोदण्ड पद्ममालालसत्करा दृष्ट्वा तां मुमुहुर्देवाः प्रणेमुरविगतज्वराः तुष्टुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां। श्रीदेवाः ऊचुः जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे जय कल्याणनिलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके जय नारायणी शान्ते जय श्रीललिते रमे जय श्रीविजये देवी स्वरी श्रीदे जयर्धिदे। नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते अणोरणुतरे लक्ष्मी महतोऽपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कटिस्ते च कुक्षिस्ते पृथिवीमता हृदयं भुवः स्वस्तिस्तु मुखं सत्यं शिरोमतं दृशश्चन्द्रार्कदहना दिशः कर्णा भुजः सुराः मरुतस्तु तवोच्छ्वासा वाचस्ते श्रुतयो मताः क्रीडाते लोकरचना सखाते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव यमाश्च नियमाश्चापि करपादननखास्तव स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ प्राणायामस्तव श्वासो रसनाते सरस्वती महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव आदौ दया धर्मपत्नी ससर्जनिखिलाः प्रजाः हृत्सा त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशङ्करी नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमो नमः या ससर्ज विराजं च ततोजं विष्णुमीश्वरं रुदं तथा सुराग्रयांश्च तस्यै लक्ष्म्यै नमो नमः त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः वाग्विभूत्यै गुरुतन्व्यै महालक्ष्म्यै नमो नमः कम्भरायै सर्वविद्या भरायै ते नमो नमः जया ललिता पाञ्चाली रमा तन्वै नमो नमः पद्मावतीरमाहंसि सुगुणाज्ञाश्रियै नमः नमः स्तुता प्रसन्नैवं छन्दयामास शब्दरैः श्रीलक्ष्मी उवाच स्तावका मे भविष्यन्ति श्रीयशो धर्मसम्भृताः विद्याविनयसम्पन्ना निरोगा दीर्घजीविनः पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसम्पदः पठनात् श्रवणादस्य
शत्रुभीतिर्विनश्यति राजभीतिः कदनानि विनश्यन्ति न संशयः भुक्तिं मुक्तिं भाग्यवृद्धिम् उत्तमां च लभेन्नरः। अथ श्री ललिता कवचम्। सनत्कुमार उवाच अथ ते कवचं दिव्या वक्षे नवरतात्मकम् येन देवासुरनर जयिष्यात् साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरम् दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौणपीं तथैव पश्चिमं भागं रक्षताद्वहनिवासिनी महावज्रेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे ललिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी पातु मामूर्ध्वतः शश्वत् देवताकुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहेन्द्रियमनः प्राणान् ज्वालामालिनिविग्रहा पालयत्वनिशं चित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा असत्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा स्थैमित्याच्च सदा पातु प्रेरयन्तः शुभं प्रति नित्याः षोडश मां पातु गजारूढाः स्वशक्तिभिः तथा हयसमारूढाः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु पातु ऋक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदा रणे तारक्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगाः सर्वगाः पातु पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजाश्वद्वीपि पञ्चास्य तारक्ष्यारूढाखिलायुधाः असङ्ख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येतत् कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। श्रीललिता देव्यार्पणमस्तु। अथ श्री महालक्ष्मी ललिता स्तोत्रम्। चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवदात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मा नन्दिनी हरिसुन्दरी पाशाङ्कुशेक्षुकोदण्ड पद्ममालालसत्करा दृष्ट्वा तां मुमुहुर्देवाः प्रणेमुरविगतज्वराः तुष्टुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां श्रीदेवाः ऊचुः जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे जय कल्याणनिलये जय सर्वकलात्मिके
जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके, जय नारायणी शान्ते, जय श्री ललिते रमे, जय श्री विजये देवी स्वरी श्रीदे जयर्धिदे। नमः सहस्रशीर्षायै सहस्राननलोचने, नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते। अणोरणुतरे लक्ष्मी महतोऽपि महीयसी, अतलं ते स्मृतौ पादौ वितलं जानुनी तव। रसातलं कटिस्ते च कुक्षिस्ते पृथिवीमता, हृदयं भुवः स्वस्तिस्तु मुखं सत्यं शिरोमतं। दृशश्चन्द्रार्कदहना दिशः कर्णा भुजः सुराः, मरुतस्तु तवोच्छ्वासा वाचस्ते श्रुतयो मताः। क्रीडाते लोकरचना सखाते परमेश्वरः, आहारस्ते सदानन्दो वासस्ते हृदयो हरेः। दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते, शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते। धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव, यमाश्च नियमाश्चापि करपादननखास्तव। स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ, प्राणायामस्तव श्वासो रसना ते सरस्वती। महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव, आदौ दया धर्मपत्नी ससर्जनिखिलाः प्रजाः। हृत्सा त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा, इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशङ्करी। नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः, सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमो नमः। या ससर्ज विराजं च ततोजं विष्णुमीश्वरं, रुदं तथा सुराग्रयांश्च तस्यै लक्ष्म्यै नमो नमः। त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः, यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः। वाग्विभूत्यै गुरुतन्व्यै महालक्ष्म्यै नमो नमः। कम्भरायै सर्वविद्या भरायै ते नमो नमः। जया ललिता पाञ्चाली रमा तन्वै नमो नमः। पद्मावतीरमाहंसि सुगुणाज्ञाश्रियै नमः। नमः स्तुता प्रसन्नैवं छन्दयामास शब्दरैः। श्रीलक्ष्मी उवाच स्तावका मे भविष्यन्ति श्रीयशो धर्मसम्भृताः, विद्याविनयसम्पन्ना निरोगा दीर्घजीविनः। पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसम्पदः, पठनाश्रवणादस्य शत्रुभीतिर्विनश्यति। राजभीतिः कदनानि विनश्यन्ति न संशयः। भुक्तिं मुक्तिं भाग्यवृद्धिम् उत्तमां च लभेन्नरः। अथ श्री ललिता कवचम्। सनत्कुमार उवाच अथ ते कवचं दिव्या वक्षे नवरतात्मकम्। येन देवासुरनर जयिष्यात् साधकः सदा। सर्वतः सर्वदात्मानं ललिता पातु सर्वगा। कामेशी पुरतः पातु भगमाली त्वनन्तरं। दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा। नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौणपी।
तथैव पश्चिमं भागं रक्षताद्वहनिवासिनी महावज्रेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मेलरिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी पातु मामूर्ध्वतः सस्वत् देवताकुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहेन्द्रियमनः प्राणान् ज्वालामालिनिविग्रहा पालयत्वनिशं चित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा असत्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा स्थैमित्याच्च सदा पातु प्रेरयन्तः शुभं प्रति नित्याः षोडश मां पातु गजारूढाः स्वशक्तिभिः तथा हयसमारूढाः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु पातु ऋक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदा रणे तारक्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगाः सर्वगाः पातु पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजाश्वद्वीपि पञ्चास्य तारक्ष्यारूढाखिलायुधाः असंख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येतत् कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी श्रीललिता देव्यार्पणमस्तु। अथ श्री महालक्ष्मी ललिता स्तोत्रम्। चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवदात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मा नन्दिनी हरिसुन्दरी पाशाङ्कुशेक्षुकोदण्ड पद्ममालालसत्करा दृष्ट्वा तां मुमुहुर्देवाः प्रणेमुरविगतज्वराः तुष्टुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां श्रीदेवाः ऊचुः जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे जय कल्याणनिलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके जय नारायणी शान्ते जय श्रीललिते रमे जय श्रीविजये देवी स्वरी श्रीदे जयर्धिदे नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते अणोरणुतरे लक्ष्मी महतोऽपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कटिस्ते च कुक्षिस्ते पृथिवीमता हृदयं भुवः स्वस्तिस्तु मुखं सत्यं शिरोमतं दृशश्चन्द्रार्कदहना दिशः कर्णा भुजः सुराः
मरुतस्तु तवोच्छ्वास वाचस्ते श्रुतयो मताः क्रीडाते लोकरचना सखाते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव यमाश्च नियमाश्चापि करपादननखास्तव स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ प्राणायामस्तव श्वासो रसनाते सरस्वती महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव आदौ दया धर्मपत्नी ससर्जनिखिलाः प्रजाः हृत्सा त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशङ्करी नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमो नमः या ससर्ज विराजं च ततोजं विष्णुमीश्वरं रुदं तथा सुराग्रयांश्च तस्यै लक्ष्म्यै नमो नमः त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः वाग्विभूत्यै गुरुतन्व्यै महालक्ष्म्यै नमो नमः कम्भरायै सर्वविद्या भरायै ते नमो नमः जया ललिता पाञ्चाली रमातन्वै नमो नमः पद्मावतीरमाहंसि सुगुणाज्ञाश्रियै नमः नमः स्तुता प्रसन्नैवं छन्दयामास शब्दरैः श्रीलक्ष्मी उवाच स्तावका मे भविष्यन्ति श्रीयशो धर्मसम्भृताः विद्याविनयसम्पन्ना निरोगा दीर्घजीविनः पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसम्पदः पठनाश्रवणादस्य शत्रुभीतिर्विनश्यति राजभीतिः कदनानि विनश्यन्ति न संशयः भुक्तिं मुक्तिं भाग्यवृद्धिम् उत्तमां च लभेन्नरः अथ श्री ललिता कवचम् सनत्कुमार उवाच अथ ते कवचं दिव्या वक्षे नवरतात्मकम् येन देवासुरनर जयिष्यात् साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरं दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौणपीं तथैव पश्चिमं भागं रक्षताद्वहनिवासिनी महावज्रेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे ललिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी पातु मामूर्ध्वतः शश्वत् देवताकुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहेन्द्रियमनः प्राणान् ज्वालामालिनिविग्रहा पालयत्वनिशं चित्ता चित्तं मे सर्वदावतु
कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा असत्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा स्थैमित्याच्च सदा पातु प्रेरयन्तः शुभं प्रति नित्याः षोडश मां पातु गजारूढाः स्वशक्तिभिः तथा हयसमारूढाः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु पातुरिक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदा रणे तारक्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगाः सर्वगाः पातु पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजाश्वद्वीपि पञ्चास्य तारक्ष्यारूढाखिलायुधाः असंख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येतत् कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी श्रीललितादेव्यार्पणमस्तु। अथ श्री महालक्ष्मी ललिता स्तोत्रम्। चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवदात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मा नन्दिनी हरिसुन्दरी पाशाङ्कुशेक्षुकोदण्ड पद्ममालालसत्करा दृष्ट्वा तां मुमुहुर्देवाः प्रणेमुरविगतज्वराः तुष्टुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां श्रीदेवाः ऊचुः जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे जय कल्याणनिलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके जय नारायणी शान्ते जय श्रीललिते रमे जय श्रीविजये देवी स्वरी श्रीदे जयर्धिदे नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते अणोरणुतरे लक्ष्मी महतोऽपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कटिस्ते च कुक्षिस्ते पृथिवीमता हृदयं भुवः स्वस्तिस्तु मुखं सत्यं शिरोमतं दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः मरुतस्तु तवोच्छ्वासा वाचस्ते श्रुतयो मताः क्रीडाते लोकरचना सखाते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव यमाश्च नियमाश्चापि करपादननखास्तव स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ प्राणायामस्तव श्वासो रसनाते सरस्वती महीरुहास्तेऽङ्गरुहाः
प्रभातं वसनं तव आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः हृत्सा त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशङ्करी नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमो नमः या ससर्ज विराजं च ततोजं विष्णुमीश्वरं रुदं तथा सुराग्रयांश्च तस्यै लक्ष्म्यै नमो नमः त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः वाग्विभूत्यै गुरुतन्व्यै महालक्ष्म्यै नमो नमः कम्भरायै सर्वविद्या भरायै ते नमो नमः जया ललिता पाञ्चाली रमातन्वै नमो नमः पद्मावतीरमाहंसि सुगुणाज्ञाश्रियै नमः नमः स्तुता प्रसन्नैवं छन्दयामास शब्दरैः श्रीलक्ष्मी उवाच स्तावका मे भविष्यन्ति श्रीयशो धर्मसंभृताः विद्याविनयसम्पन्ना निरोगा दीर्घजीविनः पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसम्पदः पठनाश्रवणादस्य शत्रुभीतिर्विनश्यति राजभीतिः कदनानि विनश्यन्ति न संशयः भुक्तिं मुक्तिं भाग्यवृद्धिम् उत्तमां च लभेन्नरः अथ श्री ललिता कवचम् सनत्कुमार उवाच अथ ते कवचं दिव्या वक्षे नवरतात्मकम् येन देवासुरनर जयिष्यात् साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरं दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौणपीं तथैव पश्चिमं भागं रक्षताद्वहनिवासिनी महावज्रेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे ललिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी पातु मामूर्ध्वतः शश्वत् देवताकुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहेन्द्रियमनः प्राणान् ज्वालामालिनिविग्रहा पालयत्वनिशं चित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा असत्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा स्थैमित्याच्च सदा पातु प्रेरयन्तः शुभं प्रति नित्याः षोडश मां पातु गजारूढाः स्वशक्तिभिः तथा हयसमारूढाः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु पातु ऋक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदारणे तारक्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः
भूतगाः सर्वगाः पातु पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजाश्वद्वीपि पञ्चास्य तारक्ष्यारूढाखिलायुधाः असंख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येतत् कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। श्रीललितादेव्यार्पणमस्तु। अथ श्री महालक्ष्मी ललिता स्तोत्रम्। चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवदात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मा नन्दिनी हरिसुन्दरी पाशाङ्कुशेक्षुकोदण्ड पद्ममालालसत्करा दृष्ट्वा तां मुमुहुर्देवाः प्रणेमुरविगतज्वराः तुष्टुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां। श्रीदेवाः ऊचुः जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे जय कल्याणनिलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके जय नारायणी शान्ते जय श्रीललिते रमे जय श्रीविजये देवी स्वरी श्रीदे जयर्धिदे। नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते अणोरणुतरे लक्ष्मी महतोऽपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कटिस्ते च कुक्षिस्ते पृथिवीमता हृदयं भुवः स्वस्तिस्तु मुखं सत्यं शिरोमतं दृशश्चन्द्रार्कदहना दिशः कर्णा भुजः सुराः मरुतस्तु तवोच्छ्वासा वाचस्ते श्रुतयो मताः क्रीडाते लोकरचना सखाते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव यमाश्च नियमाश्चापि करपादननखास्तव स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ प्राणायामस्तव श्वासो रसनाते सरस्वती महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव आदौ दया धर्मपत्नी ससर्जनिखिलाः प्रजाः हृत्सा त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशङ्करी नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमो नमः या ससर्ज विराजं च ततोजं विष्णुमीश्वरं रुदं तथा सुराग्रयांश्च तस्यै लक्ष्म्यै नमो नमः त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः यन्त्रतन्त्रात्मिकायै ते
जगन्मात्रे नमो नमः। वाग्विभूत्यै गुरुतन्व्यै महालक्ष्म्यै नमो नमः। कम्भरायै सर्वविद्या भरायै ते नमो नमः। जया ललिता पाञ्चाली रमा तन्वै नमो नमः। पद्मावतीरमाहंसि सुगुणाज्ञाश्रियै नमः। नमः स्तुता प्रसन्नैवं छन्दयामास शब्दरैः। श्रीलक्ष्मी उवाच स्तावका मे भविष्यन्ति श्रेयसो धर्मसम्भृताः। विद्याविनयसम्पन्ना निरोगा दीर्घजीविनः। पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसम्पदः। पठनाश्रवणादस्य शत्रुभीतिर्विनश्यति। राजभीतिः कदनानि विनश्यन्ति न संशयः। भुक्तिं मुक्तिं भाग्यवृद्धिम् उत्तमां च लभेन्नरः। अथ श्री ललिता कवचम्। सनत्कुमार उवाच अथ ते कवचं दिव्या वक्षे नवरतात्मकम्। येन देवासुरनर जयिष्यात् साधकः सदा। सर्वतः सर्वदात्मानं ललिता पातु सर्वगा। कामेशी पुरतः पातु भगमाली त्वनन्तरम्। दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा। नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौणपी। तथैव पश्चिमं भागं रक्षताद्वहनिवासिनी। महावज्रेश्वरी नित्या वायव्ये मां सदावतु। वामपार्श्वं सदा पातु इति मे ललिता ततः। माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी। पातु मामूर्ध्वतः शश्वत् देवताकुलसुन्दरी। अधो नीलपताकाख्या विजया सर्वतश्च मां। करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला। देहेन्द्रियमनः प्राणान् ज्वालामालिनिविग्रहा। पालयत्वनिसंचित्ता चित्तं मे सर्वदावतु। कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि। पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा। असत्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा। स्थैमित्याच्च सदा पातु प्रेरयन्तः शुभं प्रति। नित्याः षोडश मां पातु गजारूढाः स्वशक्तिभिः। तथा हयसमारूढाः पातु मां सर्वतः सदा। सिंहारूढास्तथा पातु पातु ऋक्षगता अपि। रथारूढाश्च मां पातु सर्वतः सर्वदा रणे। तारक्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः। भूतगाः सर्वगाः पातु पातु देव्यश्च सर्वदा। भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान्। द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम। गजाश्वद्वीपि पञ्चास्य तारक्ष्यारूढाखिलायुधाः। असङ्ख्याः शक्तयो देव्यः पातु मां सर्वतः सदा। सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकं। कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः। इत्येतत् कवचं प्रोक्तं ललितायाः शुभावहम्। यस्य सन्धारणान् मर्त्यो निर्भयो विजयी सुखी।
श्रीललितादेव्यार्पणमस्तु। अथ श्री महालक्ष्मी ललिता स्तोत्रम्। चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवदात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मा नन्दिनी हरिसुन्दरी पाशाङ्कुशेक्षुकोदण्ड पद्ममालालसत्करा दृष्ट्वा तां मुमुहुर्देवाः प्रणेमुरविगतज्वराः तुष्टुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां। श्रीदेवाः ऊचुः जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे जय कल्याणनिलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके जय नारायणी शान्ते जय श्रीललिते रमे जय श्रीविजये देवी स्वरी श्रीदे जयर्धिदे। नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते अणोरणुतरे लक्ष्मी महतोऽपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कटिस्ते च कुक्षिस्ते पृथिवीमता हृदयं भुवः स्वस्तिस्तु मुखं सत्यं शिरोमतं दृशश्चन्द्रार्कदहना दिशः कर्णा भुजः सुराः मरुतस्तु तवोच्छ्वासा वाचस्ते श्रुतयो मताः क्रीडाते लोकरचना सखाते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव यमाश्च नियमाश्चापि करपादननखास्तव स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ प्राणायामस्तव श्वासो रसनाते सरस्वती महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव आदौ दया धर्मपत्नी ससर्जनिखिलाः प्रजाः हृत्सा त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशङ्करी नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमो नमः या ससर्ज विराजं च ततोजं विष्णुमीश्वरं रुदं तथा सुराग्रयांश्च तस्यै लक्ष्म्यै नमो नमः त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः वाग्विभूत्यै गुरुतन्व्यै महालक्ष्म्यै नमो नमः कम्भरायै सर्वविद्या भरायै ते नमो नमः जया ललिता पाञ्चाली रमातन्वै नमो नमः पद्मावतीरमाहंसि सुगुणाज्ञाश्रियै नमः नमः स्तुता प्रसन्नैवं छन्दयामास शब्दरैः श्रीलक्ष्मी उवाच स्तावका मे भविष्यन्ति श्रीयशो धर्मसम्भृताः विद्याविनयसम्पन्ना निरोगा दीर्घजीविनः पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसम्पदः
पठनात् श्रवणादस्य शत्रुभीतिर्विनश्यति राजभीतिः कदनानि विनश्यन्ति न संशयः भुक्तिं मुक्तिं भाग्यवृद्धिम् उत्तमां च लभेन्नरः। अथ श्री ललिता कवचम्। सनत्कुमार उवाच अथ ते कवचं दिव्या वक्षे नवरतात्मकम् येन देवासुरनर जयिष्यात् साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरं दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौणपी तथैव पश्चिमं भागं रक्षताद्वहनिवासिनी महावज्रेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे ललिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी पातु मामूर्ध्वतः शश्वत् देवताकुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहेन्द्रियमनः प्राणान् ज्वालामालिनिविग्रहा पालयत्वनिशं चित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा असत्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा स्थैमित्याच्च सदा पातु प्रेरयन्तः शुभं प्रति नित्याः षोडश मां पातु गजारूढाः स्वशक्तिभिः तथा हयसमारूढाः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु पातु ऋक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदा रणे तारक्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगाः सर्वगाः पातु पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजाश्वद्वीपि पञ्चास्य तारक्ष्यारूढाखिलायुधाः असंख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येतत् कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। श्रीललिता देव्यार्पणमस्तु। अथ श्री महालक्ष्मी ललिता स्तोत्रम्। चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवदात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मा नन्दिनी हरिसुन्दरी पाशाङ्कुशेक्षुकोदण्ड पद्ममालालसत्करा दृष्ट्वा तां मुमुहुर्देवाः प्रणेमुरविगतज्वराः तुष्टुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां श्रीदेवाः ऊचुः जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे जय कल्याणनिलये
जय सर्वकलात्मिके, जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके, जय नारायणी शान्ते, जय श्री ललिते रमे, जय श्री विजये देवी स्वरी श्रीदे जयर्धिदे। नमः सहस्रशीर्षायै सहस्राननलोचने, नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते, अणोरणुतरे लक्ष्मी महतोऽपि महीयसी, अतलं ते स्मृतौ पादौ वितलं जानुनी तव, रसातलं कटिस्ते च कुक्षिस्ते पृथिवीमता, हृदयं भुवः स्वस्तिस्तु मुखं सत्यं शिरोमतं, दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः, मरुतस्तु तवोच्छ्वासा वाचस्ते श्रुतयो मताः, क्रीडाते लोकरचना सखाते परमेश्वरः, आहारस्ते सदानन्दो वासस्ते हृदयो हरेः, दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते, शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते, धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव, यमाश्च नियमाश्चापि करपादननखास्तव, स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ, प्राणायामस्तव श्वासो रसनाते सरस्वती, महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव, आदौ दया धर्मपत्नी ससर्जनिखिलाः प्रजाः, हृत्सा त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा, इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशङ्करी, नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः, सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमो नमः, या ससर्ज विराजं च ततोजं विष्णुमीश्वरं, रुदं तथा सुराग्रयांश्च तस्यै लक्ष्म्यै नमो नमः, त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः, यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः, वाग्विभूत्यै गुरुतन्व्यै महालक्ष्म्यै नमो नमः, कम्भरायै सर्वविद्या भरायै ते नमो नमः, जया ललिता पाञ्चाली रमा तन्वै नमो नमः, पद्मावती रमाहंसि सुगुणाज्ञाश्रियै नमः, नमः स्तुता प्रसन्नैवं छन्दयामास शब्दरैः, श्रीलक्ष्मी उवाच स्तावका मे भविष्यन्ति श्रीयशो धर्मसम्भृताः, विद्याविनयसम्पन्ना निरोगा दीर्घजीविनः, पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसम्पदः, पठनाश्रवणादस्य शत्रुभीतिर्विनश्यति, राजभीतिः कदनानि विनश्यन्ति न संशयः, भुक्तिं मुक्तिं भाग्यवृद्धिम् उत्तमां च लभेन्नरः। अथ श्री ललिता कवचम्। सनत्कुमार उवाच अथ ते कवचं दिव्या वक्षे नवरतात्मकम्, येन देवासुरनर जयिष्यात् साधकः सदा, सर्वतः सर्वदात्मानं ललिता पातु सर्वगा, कामेशी पुरतः पातु भगमाली त्वनन्तरम्, दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा, नित्यक्लिन्नाथ भेरुण्डा
दिशं मे पातु कौणपी तथैव पश्चिमं भागं रक्षताद्वहनिवासिनी महावज्रेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मेलरिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी पातु मामूर्ध्वतः सस्वत् देवताकुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहेन्द्रियमनः प्राणान् ज्वालामालिनिविग्रहा पालयत्वनिशं चित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा असत्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा स्थैमित्याच्च सदा पातु प्रेरयन्तः शुभं प्रति नित्याः षोडश मां पातु गजारूढाः स्वशक्तिभिः तथा हयसमारूढाः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु ऋक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदा रणे तारक्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगाः सर्वगाः पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजाश्वद्वीपि पञ्चास्य तारक्ष्यारूढाखिलायुधाः असंख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येतत् कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी श्रीललितादेव्यार्पणमस्तु। अथ श्री महालक्ष्मी ललिता स्तोत्रम्। चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवदात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मा नन्दिनी हरिसुन्दरी पाशाङ्कुशेक्षुकोदण्ड पद्ममालालसत्करा दृष्ट्वा तां मुमुहुर्देवाः प्रणेमुरविगतज्वराः तुष्टुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां श्रीदेवाः ऊचुः जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे जय कल्याणनिलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके जय नारायणी शान्ते जय श्रीललिते रमे जय श्रीविजये देवी स्वरी श्रीदे जयर्धिदे नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते अणोरणुतरे लक्ष्मी महतोऽपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कटिस्ते च कुक्षिस्ते पृथिवीमता हृदयं भुवः स्वस्तिस्तु मुखं सत्यं शिरोमतं दृशश्चन्द्रार्कदहना
दिशः कर्णाभुजः सुराः मरुतस्तु तवोच्छ्वासा वाचस्ते श्रुतयो मताः क्रीडाते लोकरचना सखाते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव यमाश्च नियमाश्चापि करपादननखास्तव स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ प्राणायामस्तव श्वासो रसनाते सरस्वती महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव आदौ दया धर्मपत्नी ससर्जनिखिलाः प्रजाः हृत्सा त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशङ्करी नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमो नमः या ससर्ज विराजं च ततोजं विष्णुमीश्वरं रुदं तथा सुराग्रयांश्च तस्यै लक्ष्म्यै नमो नमः त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः वाग्विभूत्यै गुरुतन्व्यै महालक्ष्म्यै नमो नमः कम्भरायै सर्वविद्या भरायै ते नमो नमः जया ललिता पाञ्चाली रमातन्वै नमो नमः पद्मावतीरमाहंसि सुगुणाज्ञाश्रियै नमः नमः स्तुता प्रसन्नैवं छन्दयामास शब्दरैः श्रीलक्ष्मी उवाच स्तावका मे भविष्यन्ति श्रीयशो धर्मसम्भृताः विद्याविनयसम्पन्ना निरोगा दीर्घजीविनः पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसम्पदः पठनाश्रवणादस्य शत्रुभीतिर्विनश्यति राजभीतिः कदनानि विनश्यन्ति न संशयः भुक्तिं मुक्तिं भाग्यवृद्धिम् उत्तमां च लभेन्नरः अथ श्री ललिता कवचम् सनत्कुमार उवाच अथ ते कवचं दिव्या वक्षे नवरतात्मकम् येन देवासुरनर जयिष्यात् साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरं दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौणपीं तथैव पश्चिमं भागं रक्षताद्वहनिवासिनी महावज्रेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे ललिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी पातु मामूर्ध्वतः शश्वत् देवताकुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहेन्द्रियमनः प्राणान् ज्वालामालिनिविग्रहा पालयत्वनिशं चित्ता
चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा असत्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा स्थैमित्याच्च सदा पातु प्रेरयन्तः शुभं प्रति नित्याः षोडश मां पातु गजारूढाः स्वशक्तिभिः तथा हयसमारूढाः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु पातुरिक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदा रणे तारक्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगाः सर्वगाः पातु पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजाश्वद्वीपि पञ्चास्य तारक्ष्यारूढाखिलायुधाः असंख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येतत् कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी श्रीललिता देव्यार्पणमस्तु। अथ श्री महालक्ष्मी ललिता स्तोत्रम्। चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवदात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मा नन्दिनी हरिसुन्दरी पाशाङ्कुशेक्षुकोदण्ड पद्ममालालसत्करा दृष्ट्वा तां मुमुहुर्देवाः प्रणेमुरविगतज्वराः तुष्टुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां श्रीदेवाः ऊचुः जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे जय कल्याणनिलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके जय नारायणी शान्ते जय श्रीललिते रमे जय श्रीविजये देवी स्वरी श्रीदे जयर्धिदे नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते अणोरणुतरे लक्ष्मी महतोऽपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कटिस्ते च कुक्षिस्ते पृथिवीमता हृदयं भुवः स्वस्तिस्तु मुखं सत्यं शिरोमतं दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः मरुतस्तु तवोच्छ्वासा वाचस्ते श्रुतयो मताः क्रीडाते लोकरचना सखाते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव यमाश्च नियमाश्चापि करपादननखास्तव स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ प्राणायामस्तव श्वासो रसनाते सरस्वती
महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः हृत्सा त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशङ्करी नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमो नमः या ससर्ज विराजं च ततोजं विष्णुमीश्वरं रुदं तथा सुराग्रयांश्च तस्यै लक्ष्म्यै नमो नमः त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः वाग्विभूत्यै गुरुतन्व्यै महालक्ष्म्यै नमो नमः कम्भरायै सर्वविद्या भरायै ते नमो नमः जया ललिता पाञ्चाली रमातन्वै नमो नमः पद्मावतीरमाहंसि सुगुणाज्ञाश्रियै नमः नमः स्तुता प्रसन्नैवं छन्दयामास शब्दरैः श्रीलक्ष्मी उवाच स्तावका मे भविष्यन्ति श्रीयशो धर्मसम्भृताः विद्याविनयसम्पन्ना निरोगा दीर्घजीविनः पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसम्पदः पठनाश्रवणादस्य शत्रुभीतिर्विनश्यति राजभीतिः कदनानि विनश्यन्ति न संशयः भुक्तिं मुक्तिं भाग्यवृद्धिम् उत्तमां च लभेन्नरः अथ श्री ललिता कवचम् सनत्कुमार उवाच अथ ते कवचं दिव्या वक्षे नवरतात्मकम् येन देवासुरनर जयी स्यात् साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरं दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौणपीं तथैव पश्चिमं भागं रक्षताद्वहनिवासिनी महावज्रेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे ललिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी पातु मामूर्ध्वतः शश्वत् देवताकुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहेन्द्रियमनः प्राणान् ज्वालामालिनिविग्रहा पालयत्वनिशं चित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा असत्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा स्थैमित्याच्च सदा पातु प्रेरयन्तः शुभं प्रति नित्याः षोडश मां पातु गजारूढाः स्वशक्तिभिः तथा हयसमारूढाः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु पातु ऋक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदा रणे तारक्ष्यारूढाश्च मां पातु
तथा व्योमगताश्च ताः भूतगाः सर्वगाः पातु पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजाश्वद्वीपि पञ्चास्य तारक्ष्यारूढाखिलायुधाः असंख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येतत् कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। श्रीललितादेव्यार्पणमस्तु। अथ श्री महालक्ष्मी ललिता स्तोत्रम्। चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवदात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मा नन्दिनी हरिसुन्दरी पाशाङ्कुशेक्षुकोदण्ड पद्ममालालसत्करा दृष्ट्वा तां मुमुहुर्देवाः प्रणेमुरविगतज्वराः तुष्टुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां। श्रीदेवाः ऊचुः जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे जय कल्याणनिलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके जय नारायणी शान्ते जय श्रीललिते रमे जय श्रीविजये देवी स्वरी श्रीदे जयर्धिदे। नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते अणोरणुतरे लक्ष्मी महतोऽपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कटिस्ते च कुक्षिस्ते पृथिवीमता हृदयं भुवः स्वस्तिस्तु मुखं सत्यं शिरोमतं दृशश्चन्द्रार्कदहना दिशः कर्णा भुजः सुराः मरुतस्तु तवोच्छ्वासा वाचस्ते श्रुतयो मताः क्रीडाते लोकरचना सखाते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव यमाश्च नियमाश्चापि करपादननखास्तव स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ प्राणायामस्तव श्वासो रसनाते सरस्वती महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव आदौ दया धर्मपत्नी ससर्जनिखिलाः प्रजाः हृत्सा त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशङ्करी नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमो नमः या ससर्ज विराजं च ततोजं विष्णुमीश्वरं रुदं तथा सुराग्रयांश्च तस्यै लक्ष्म्यै नमो नमः त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः
यन्त्रतन्त्रात्मिकायै जगन्मात्रे नमो नमः। वाग्विभूत्यै गुरुतन्व्यै महालक्ष्म्यै नमो नमः। कम्भरायै सर्वविद्या भरायै ते नमो नमः। जया ललिता पाञ्चाली रमातन्वै नमो नमः। पद्मावतीरमाहंसि सुगुणाज्ञाश्रियै नमः। नमः स्तुता प्रसन्नैवं छन्दयामास शब्दरैः। श्रीलक्ष्मी उवाच स्तावका मे भविष्यन्ति श्रेयसो धर्मसम्भृताः। विद्याविनयसम्पन्ना निरोगा दीर्घजीविनः। पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसम्पदः। पठनाश्रवणादस्य शत्रुभीतिर्विनश्यति। राजभीतिः कदनानि विनश्यन्ति न संशयः। भुक्तिं मुक्तिं भाग्यवृद्धिम् उत्तमां च लभेन्नरः। अथ श्री ललिता कवचम्। सनत्कुमार उवाच अथ ते कवचं दिव्या वक्षे नवरतात्मकम्। येन देवासुरनर जयिष्यात् साधकः सदा। सर्वतः सर्वदात्मानं ललिता पातु सर्वगा। कामेशी पुरतः पातु भगमाली त्वनन्तरम्। दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा। नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौणपीं। तथैव पश्चिमं भागं रक्षताद्वहनिवासिनी। महावज्रेश्वरी नित्या वायव्ये मां सदावतु। वामपार्श्वं सदा पातु इति मे ललिता ततः। माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी। पातु मामूर्ध्वतः शश्वत् देवताकुलसुन्दरी। अधो नीलपताकाख्या विजया सर्वतश्च मां। करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला। देहेन्द्रियमनः प्राणान् ज्वालामालिनिविग्रहा। पालयत्वनिशं चित्ता चित्तं मे सर्वदावतु। कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि। पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा। असत्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा। स्थैमित्याच्च सदा पातु प्रेरयन्तः शुभं प्रति। नित्याः षोडश मां पातु गजारूढाः स्वशक्तिभिः। तथा हयसमारूढाः पातु मां सर्वतः सदा। सिंहारूढास्तथा पातु पातु ऋक्षगता अपि। रथारूढाश्च मां पातु सर्वतः सर्वदा रणे। तारक्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः। भूतगाः सर्वगाः पातु पातु देव्यश्च सर्वदा। भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम। गजाश्वद्वीपि पञ्चाश्च तारक्ष्यारूढाखिलायुधाः। असंख्याः शक्तयो देव्यः पातु मां सर्वतः सदा। सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकम्। कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः। इत्येतत् कवचं प्रोक्तं ललितायाः शुभावहम्। यस्य सन्धारणान् मर्त्यो
निर्भयो विजयी सुखी। श्रीललिता देव्यार्पणमस्तु। अथ श्री महालक्ष्मी ललिता स्तोत्रम्। चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवदात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मा नन्दिनी हरिसुन्दरी पाशाङ्कुशेक्षुकोदण्ड पद्ममालालसत्करा दृष्ट्वा तां मुमुहुर्देवाः प्रणेमुरविगतज्वराः तुष्ट उः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां। श्रीदेवाः ऊचुः जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे जय कल्याणनिलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके जय नारायणी शान्ते जय श्रीललिते रमे जय श्रीविजये देवी स्वरी श्रीदे जयर्धिदे। नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते अणोरणुतरे लक्ष्मी महतोऽपि महीयसी। अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कटिस्ते च कुक्षिस्ते पृथिवीमता हृदयं भुवः स्वस्तिस्तु मुखं सत्यं शिरोमतं दृशश्चन्द्रार्कदहना दिशः कर्णा भुजः सुराः मरुतस्तु तवोच्छ्वासा वाचस्ते श्रुतयो मताः क्रीडाते लोकरचना सखाते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव यमाश्च नियमाश्चापि करपादननखास्तव स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ प्राणायामस्तव श्वासो रसनाते सरस्वती महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव आदौ दया धर्मपत्नी ससर्जनिखिलाः प्रजाः हृत्सा त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशङ्करी नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमो नमः या ससर्ज विराजं च ततोजं विष्णुमीश्वरं रुदं तथा सुराग्रयांश्च तस्यै लक्ष्म्यै नमो नमः त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः वाग्विभूत्यै गुरुतन्व्यै महालक्ष्म्यै नमो नमः कम्भरायै सर्वविद्या भरायै ते नमो नमः जया ललिता पाञ्चाली रमा तन्वै नमो नमः पद्मावती रमाहंसि सुगुणाज्ञाश्रियै नमः नमः स्तुता प्रसन्नैवं छन्दयामास शब्दरैः श्रीलक्ष्मी उवाच स्तावका मे भविष्यन्ति श्रीयशो धर्मसम्भृताः विद्याविनयसम्पन्ना निरोगा दीर्घजीविनः पुत्रमित्रकलत्राढ्या
भविष्यन्ति सुसम्पदः पठनात् श्रवणादस्य शत्रुभीतिर्विनश्यति राजभीतिः कदनानि विनश्यन्ति न संशयः भुक्तिं मुक्तिं भाग्यवृद्धिम् उत्तमां च लभेन्नरः। अथ श्री ललिता कवचम्। सनत्कुमार उवाच अथ ते कवचं दिव्या वक्षे नवरतात्मकम् येन देवासुरनर जयिष्यात् साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरं दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौणपी तथैव पश्चिमं भागं रक्षताद्वहनिवासिनी महावज्रेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे ललिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी पातु मामूर्ध्वतः शश्वत् देवताकुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहेन्द्रियमनः प्राणान् ज्वालामालिनिविग्रहा पालयत्वनिशं चित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा असत्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा स्थैमित्याच्च सदा पातु प्रेरयन्तः शुभं प्रति नित्याः षोडश मां पातु गजारूढाः स्वशक्तिभिः तथा हयसमारूढाः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु पातु ऋक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदा रणे तारक्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगाः सर्वगाः पातु पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजाश्वद्वीपि पञ्चास्य तारक्ष्यारूढाखिलायुधाः असंख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येतत् कवचं प्रोक्तं ललितायाः शुभावहम् यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। श्रीललितादेव्यार्पणमस्तु।